गोविन्द ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीं भगवये श्रीर्मा देवी विशदां तां सोऽस्थितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं सुप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो भगवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवशिष्टामदारां तां पद्मिनीं हीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मुनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहो भक्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागं रूपमह्नस्य मयि श्रीश्रयतां इषः कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्ममालिनीं स्निग्धालिजिग्लीतवसमे गृहे च देवीं मातरकं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् इन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपद्मं महि सन्निधस्व ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् गोविन्द गोविन्द।